श्री धनलक्ष्मी स्तोत्र। श्री धनदा उवाच। देवी देवमुपागम्य नीलकण्ठं मम प्रियं कृपया पार्वती प्राह शङ्करं करुणाकरं। श्रीदेव्युवाच। ब्रूहि वल्लभ साधूनां दरिद्राणां कुटुम्बिनां दरिद्रदलनोपाय मञ्जसेव धनप्रदां। श्रीशिव उवाच। पूजयन् पार्वती वाक्य मिदमाह महेश्वरः उचितं जगदम्बासि तव भूतानुकम्पया। ससीतं सानुजं रामं साञ्जनेयं सहानुगं प्रणम्य परमानन्दं वक्ष्येऽहं स्तोत्रमुत्तमं। धनदं श्रद्धानानां सद्यः सुलभकारकं योगक्षेमकरं सत्यं सत्यमेव वचो मम। पठन्तः पाठयन्तोऽपि ब्राह्मणे रास्तिकोत्तमेः धनलाभो भवेदासु नाशमेति दरिद्रता। भूभवां शम्भवां भूत्यै भक्तिकल्पलतां शुभां प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणीं। धर्मदे धनदे देवी दानशीले दयाकरे त्वं प्रसीद महेशानि यदर्थं प्रार्थयाम्यहं। धरामरप्रिये पुण्ये धन्ये धनदपूजिते सुधनं धार्मिकं देहि यजमानाय सत्वरं। रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये शिखि सखमनोमूर्ते प्रसीद प्रणते मयि। आरक्तचरणाम्भोजे सिद्धि सर्वार्थदायिके दिव्यांबरधरे दिव्ये दिव्यमाल्योपशोभिते समस्तगुणसंपन्ने सर्वलक्षणलक्षिते शरच्चन्द्रमुखे नीले नीलनीरजलोचने चञ्चरीकचमूचारु श्रीहारकुटिलालके मत्ते भगवती मातः कलकण्ठरवामृते। हासावलोकनैर्दिव्यैर्भक्तिचिन्तापहारिके रूपलावण्यतारुण्य कारुण्यगुणभाजने क्वणत्कङ्कणमञ्जीरे लसल्लीलाकराम्बुजे रुद्रप्रकाशिते तत्त्वे धर्माधारे धरातले प्रयच्छ यजमानाय धनं धर्मैकसाधनं। मातस्त्वं मे विलम्बेन दिशस्व जगदम्बिके कृपया करुणागारे प्रार्थितं कुरु मे शुभे। वसुधे वसुधारूपे वसुवासववन्दिते धनदे यजमानाय वरदे वरदा भव। ब्रह्मण्यैर्ब्राह्मणैः पूज्ये पार्वती शिवशंकरे स्तोत्रं दरिद्रता व्याधि शमनं सुधनप्रदं। श्रीकरे शंकरे श्रीदे प्रसीद मयि किंकरे। पार्वतीश प्रसादेन सुरेश किंकरे ऋतं श्रद्धया ये पठिष्यन्ति पाठयिष्यन्ति भक्तितः। सहस्रमयुतं लक्ष्यं धनलाभो भवेत् ध्रुवं। धनदाय नमस्तुभ्यं निधिपद्माधिपाय च भवन्तु तत्प्रसादान्मे धनधान्यादिसम्पदः। देवी देवमुपागम्य नीलकण्ठं मम प्रियं कृपया पार्वती प्राह शङ्करं करुणाकरं। श्रीदेव्युवाच। ब्रूहि वल्लभ साधूनां दरिद्राणां कुटुम्बिनां। दरिद्रदलनोपाय मञ्जसेवधनप्रदां। श्रीशिव उवाच पूजयन् पार्वती वाक्यमिदमाह महेश्वरः उचितं जगदम्बासि तव भूतानुकम्पया ससीतं सानुजं रामं साञ्जनेयं सहानुगं प्रणम्य परमानन्दं वक्ष्येऽहं स्तोत्रमुत्तमं धनदं श्रद्धानानां सद्यः सुलभकारकं योगक्षेमकरं सत्यं सत्यमेव वचो मम। पठन्तः पाठयन्तोऽपि ब्राह्मणे रास्तिकोत्तमेः धनलाभो भवेदासु नाशमेति दरिद्रता। भूभवां शम्भवां भूत्यै भक्तिकल्पलतां शुभां प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणीं। धर्मदे धनदे देवी दानशीले दयाकरे त्वं प्रसीद महेशानि यदर्थं प्रार्थयाम्यहम्। धरामरप्रिये पुण्ये धन्ये धनदपूजिते सुधनं धार्मिकं देहि यजमानाय सत्वरं। रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये शिखि सखमनोमूर्ते प्रसीद प्रणते मयि। आरक्तचरणाम्भोजे सिद्धि सर्वार्थदायिके दिव्यांबरधरे दिव्ये दिव्यमाल्योपशोभिते समस्तगुणसंपन्ने सर्वलक्षणलक्षिते शरच्चन्द्रमुखे नीले नीलनीरजलोचने चंचरीकचमूचारु श्रीहार कुटिलालके मत्ते भगवती मातः कलकण्ठरवामृते। हासावलोकनैर्दिव्यैर्भक्तिचिन्तापहारिके रूपलावण्यतारुण्य कारुण्य गुणभाजने क्वणत्कङ्कणमञ्जीरे लसल्लीलाकराम्बुजे रुद्रप्रकाशिते तत्त्वे धर्माधारे धरालले प्रयच्छ यजमानाय धनं धर्मैकसाधनं मातस्त्वं मे विलम्बेन दिशस्व जगदम्बिके। कृपया करुणागारे प्रार्थितं कुरु मे शुभे वसुधे वसुधारूपे वसुवासववन्दिते धनदे यजमानाय वरदे वरदा भव। ब्रह्मण्यैर्ब्राह्मणे पूज्ये पार्वती शिवशंकरे स्तोत्रं दरिद्रता व्याधि शमनं सुधनप्रदं श्रीकरे शंकरे श्रीदे प्रसीद मयि किंकरे। पार्वतीश प्रसादेन सुरेश किंकरे ऋतं श्रद्धया ये पठिष्यन्ति पाठयिष्यन्ति भक्तितः सहस्रमयुतं लक्ष्यं धनलाभो भवेत् ध्रुवं धनदाय नमस्तुभ्यं निधिपद्माधिपाय च। भवन्तु तत्प्रसादान्मे धनधान्यादिसम्पदः। देवी देवमुपागम्य नीलकण्ठं मम प्रियं कृपया पार्वती प्राह शंकरं करुणाकरं। श्रीदेव्युवाच ब्रूहि वल्लभ साधूनां दरिद्राणां कुटुम्बिनां दरिद्रदलनोपाय मञ्जसेवधनप्रदां। श्रीशिव उवाच पूजयन् पार्वती वाक्यमिदमाह महेश्वरः उचितं जगदम्बासि तव भूतानुकम्पया ससीतं सानुजं रामं साञ्जनेयं सहानुगं। प्रणम्य परमानन्दं वक्ष्येऽहं स्तोत्रमुत्तमं। धनदं श्रद्धानानां सद्यः सुलभकारकं योगक्षेमकरं सत्यं सत्यमेव वचो मम। पठन्तः पाठयन्तोऽपि ब्राह्मणैरास्तिकोत्तमैः धनलाभो भवेदासु नाशमेति दरिद्रता। भूभवां शम्भवां भूत्यै भक्तिकल्पलतां शुभां प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणीं। धर्मदे धनदे देवी दानशीले दयाकरे त्वं प्रसीद महेशानि यदर्थं प्रार्थयाम्यहम्। धरामरप्रिये पुण्ये धन्ये धनदपूजिते सुधनं धार्मिकं देहि यजमानाय सत्वरं। रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये शिखि सखमनोमूर्ते प्रसीद प्रणते मयि। आरक्तचरणाम्भोजे सिद्धि सर्वार्थदायिके दिव्यांबरधरे दिव्ये दिव्यमाल्योपशोभिते समस्तगुणसंपन्ने सर्वलक्षणलक्षिते शरच्चन्द्रमुखे नीले नीलनीरजलोचने चञ्चरीकचमूचारु श्रीहारकुटिलालके मत्ते भगवती मातः कलकण्ठरवामृते। हासावलोकनैर्दिव्यैर्भक्तिचिन्तापहारिके रूपलावण्यतारुण्य कारुण्यगुणभाजने क्वणत्कङ्कणमञ्जीरे लसल्लीलाकराम्बुजे रुद्रप्रकाशिते तत्त्वे धर्माधारे धरालले प्रयच्छ यजमानाय धनं धर्मैकसाधनं मातस्त्वं मे विलम्बेन दिशस्व जगदम्बिके। कृपया करुणागारे प्रार्थितं कुरु मे शुभे वसुधे वसुधारूपे वसुवासववन्दिते धनदे यजमानाय वरदे वरदा भव। ब्रह्मण्यैर्ब्राह्मणैः पूज्ये पार्वती शिवशंकरे स्तोत्रं दरिद्रता व्याधि शमनं सुधनप्रदं श्रीकरे शंकरे श्रीदे प्रसीद मयि किंकरे। पार्वतीश प्रसादेन सुरेश किंकरे ऋतं श्रद्धया ये पठिष्यन्ति पाठयिष्यन्ति भक्तितः सहस्रमयुतं लक्ष्यं धनलाभो भवेत् ध्रुवं धनदाय नमस्तुभ्यं निधिपद्माधिपाय च। भवन्तु तत्प्रसादान्मे धनधान्यादिसम्पदः। देवी देवमुपागम्य नीलकण्ठं मम प्रियं कृपया पार्वती प्राह शंकरं करुणाकरं। श्रीदेव्युवाच ब्रूहि वल्लभ साधूनां दरिद्राणां कुटुम्बिनां दरिद्रदलनोपाय मञ्जसेव धनप्रदां। श्रीशिव उवाच पूजयन् पार्वती वाक्य मिदमाह महेश्वरः उचितं जगदम्बासि तव भूतानुकम्पया। ससीतं सानुजं रामं साञ्जनेयं सहानुगं प्रणम्य परमानन्दं वक्ष्येऽहं स्तोत्रमुत्तमं। धनदं श्रद्धानानां सद्यः सुलभकारकं योगक्षेमकरं सत्यं सत्यमेव वचो मम। पठन्तः पाठयन्तोऽपि ब्राह्मणैरास्तिकोत्तमैः धनलाभो भवेदासु। नाशमेति दरिद्रता। भूभवां संभवां भूत्यै भक्तिकल्पलतां शुभां प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणीं। धर्मदे धनदे देवी दानशीले दया करे त्वं प्रसीद महेशानि यदर्थं प्रार्थयाम्यहम्। धरामरप्रिये पुण्ये धन्ये धनदपूजिते सुधनं धार्मिकं देहि यजमानाय सत्वरं। रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये शिखि सखमनोमूर्ते प्रसीद प्रणते मयि। आरक्तचरणाम्भोजे सिद्धि सर्वार्थदायिके दिव्यांबरधरे दिव्ये दिव्यमाल्योपशोभिते समस्तगुणसंपन्ने सर्वलक्षणलक्षिते शरच्चन्द्रमुखे नीले नीलनीरजलोचने चंचरीकचमूचारु श्रीहार कुटिलालके मत्ते भगवती मातः कलकण्ठरवामृते। हासावलोकनैर्दिव्यैर्भक्तिचिन्तापहारिके रूपलावण्यतारुण्य कारुण्य गुणभाजने क्वणत्कङ्कणमञ्जीरे लसल्लीलाकराम्बुजे रुद्रप्रकाशिते तत्त्वे धर्माधारे धरालले प्रयच्छ यजमानाय धनं धर्मैकसाधनं मातस्त्वं मे विलम्बेन दिशस्व जगदम्बिके। कृपया करुणागारे प्रार्थितं कुरु मे शुभे वसुधे वसुधारूपे वसुवासववन्दिते धनदे यजमानाय वरदे वरदा भव। ब्रह्मण्यैर्ब्राह्मणैः पूज्ये पार्वती शिवशंकरे स्तोत्रं दरिद्रता व्याधि शमनं सुधनप्रदं श्रीकरे शंकरे श्रीदे प्रसीद मयि किङ्करे। पार्वतीश प्रसादेन सुरेश किङ्करे ऋतं श्रद्धया ये पठिष्यन्ति पाठयिष्यन्ति भक्तितः सहस्रमयुतं लक्ष्यं धनलाभो भवेत् ध्रुवं धनदाय नमस्तुभ्यं निधिपद्माधिपाय च। भवन्तु तत्प्रसादान्मे धनधान्यादिसम्पदः। देवी देवमुपागम्य नीलकण्ठं मम प्रियं कृपया पार्वती प्राह शंकरं करुणाकरं। श्रीदेव्युवाच ब्रूहि वल्लभ साधूनां दरिद्राणां कुटुम्बिनां दरिद्रदलनोपाय मञ्जसेव धनप्रदां। श्रीशिव उवाच पूजयन् पार्वती वाक्य मिदमाह महेश्वरः उचितं जगदम्बासि तव भूतानुकम्पया। ससीतं सानुजं रामं साञ्जनेयं सहानुगं प्रणम्य परमानन्दं वक्ष्येऽहं स्तोत्रमुत्तमं। धनदं श्रद्धानानां सद्यः सुलभकारकं योगक्षेमकरं सत्यं सत्यमेव वचो मम। पठन्तः पाठयन्तोऽपि ब्राह्मणैरास्तिकोत्तमैः धनलाभो भवेदासु नाशमेति दरिद्रता। भूभवां संभवां भूत्यै भक्तिकल्पलतां शुभां प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणीं। धर्मदे धनदे देवी दानशीले दया करे त्वं प्रसीद महेशानि। यदर्थं प्रार्थयाम्यहं। धरामरप्रिये पुण्ये धन्ये धनदपूजिते सुधनं धार्मिकं देहि यजमानाय सत्वरं। रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये शिखि सखमनोमूर्ते प्रसीद प्रणते मयि। आरक्तचरणाम्भोजे सिद्धि सर्वार्थदायिके दिव्यांबरधरे दिव्ये दिव्यमाल्योपशोभिते समस्तगुणसंपन्ने सर्वलक्षणलक्षिते शरच्चन्द्रमुखे नीले नीलनीरजलोचने चंचरीकचमूचारु श्रीहार कुटिलालके मत्ते भगवती मातः कलकण्ठरवामृते। हासावलोकनैर्दिव्यैर्भक्तिचिन्तापहारिके रूपलावण्यतारुण्य कारुण्य गुणभाजने क्वणत्कङ्कणमञ्जीरे लसल्लीलाकराम्बुजे रुद्रप्रकाशिते तत्त्वे धर्माधारे धरालले प्रयच्छ यजमानाय धनं धर्मैकसाधनं मातस्त्वं मे विलम्बेन दिशस्व जगदम्बिके। कृपया करुणागारे प्रार्थितं कुरु मे शुभे वसुधे वसुधारूपे वसुवासववन्दिते धनदे यजमानाय वरदे वरदा भव। ब्रह्मण्यैर्ब्राह्मणे पूज्ये पार्वती शिवशंकरे स्तोत्रं दरिद्रता व्याधि शमनं सुधनप्रदं श्रीकरे शंकरे श्रीदे प्रसीद मयि किंकरे। पार्वतीश प्रसादेन सुरेश किंकरे ऋतं श्रद्धया ये पठिष्यन्ति पाठयिष्यन्ति भक्तितः सहस्रमयुतं लक्ष्यं धनलाभो भवेत् ध्रुवं धनदाय नमस्तुभ्यं निधिपद्माधिपाय च। भवन्तु तत्प्रसादान्मे धनधान्यादिसम्पदः। देवी देवमुपागम्य नीलकण्ठं मम प्रियं कृपया पार्वती प्राह शंकरं करुणाकरं। श्रीदेव्युवाच ब्रूहि वल्लभ साधूनां दरिद्राणां कुटुम्बिनां दरिद्रदलनोपाय मञ्जसेव धनप्रदां। श्रीशिव उवाच पूजयन् पार्वती वाक्य मिदमाह महेश्वरः उचितं जगदम्बासि तव भूतानुकम्पया। ससीतं सानुजं रामं साञ्जनेयं सहानुगं प्रणम्य परमानन्दं वक्ष्येऽहं स्तोत्रमुत्तमं। धनदं श्रद्धानानां सद्यः सुलभकारकं योगक्षेमकरं सत्यं सत्यमेव वचो मम। पठन्तः पाठयन्तोऽपि ब्राह्मणैरास्तिकोत्तमैः धनलाभो भवेदासु नाशमेति दरिद्रता। भूभवां शम्भवां भूत्यै भक्तिकल्पलतां शुभां प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणीं। धर्मदे धनदे देवी दानशीले दयाकरे त्वं प्रसीद महेशानि यदर्थं प्रार्थयाम्यहं। धरामरप्रिये पुण्ये धन्ये धनदपूजिते सुधनं धार्मिकं देहि यजमानाय सत्वरं। रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये शिखि सखमनोमूर्ते। प्रसीद प्रणते मयि। आरक्तचरणाम्भोजे सिद्धि सर्वार्थदायिके दिव्यांबरधरे दिव्ये दिव्यमाल्योपशोभिते समस्तगुणसंपन्ने सर्वलक्षणलक्षिते शरच्चन्द्रमुखे नीले नीलनीरजलोचने चंचरीकचमूचारु श्रीहार कुटिलालके मत्ते भगवती मातः कलकंठरवामृते हासावलोकनैर्दिव्यैर् भक्तिचिन्तापहारिके रूपलावण्यतारुण्य कारुण्य गुणभाजने क्वणत्कङ्कणमञ्जीरे लसल्लीलाकराम्बुजे रुद्रप्रकाशिते तत्त्वे धर्माधारे धरालले प्रयच्छ यजमानाय धनं धर्मैकसाधनं मातस्त्वं मे विलम्बेन दिशस्व जगदम्बिके कृपया करुणागारे प्रार्थितं कुरु मे शुभे वसुधे वसुधारूपे वसुवासववन्दिते धनदे यजमानाय वरदे वरदा भव ब्रह्मण्यैर्ब्राह्मणैः पूज्ये पार्वती शिवशंकरे स्तोत्रं दरिद्रता व्याधि शमनं सुधनप्रदं श्रीकरे शंकरे श्रीदे प्रसीद मयि किंकरे पार्वतीश प्रसादेन सुरेश किंकरे ऋतं श्रद्धया ये पठिष्यन्ति पाठयिष्यन्ति भक्तितः सहस्रमयुतं लक्ष्यं धनलाभो भवेत् ध्रुवं धनदाय नमस्तुभ्यं निधिपद्माधिपाय च भवन्तु तत्प्रसादान्मे धनधान्यादिसम्पदः। देवी देवमुपागम्य नीलकण्ठं मम प्रियं कृपया पार्वती प्राह शंकरं करुणाकरं। श्रीदेव्युवाच ब्रूहि वल्लभ साधूनां दरिद्राणां कुटुम्बिनां दरिद्रदलनोपाय मञ्जसेव धनप्रदां। श्रीशिव उवाच पूजयन् पार्वती वाक्यमिदमाह महेश्वरः उचितं जगदम्बासि तव भूतानुकम्पया ससीतं सानुजं रामं साञ्जनेयं सहानुगं प्रणम्य परमानन्दं वक्ष्येऽहं स्तोत्रमुत्तमं धनदं श्रद्धानानां सद्यः सुलभकारकं योगक्षेमकरं सत्यं सत्यमेव वचो मम। पठन्तः पाठयन्तोऽपि ब्राह्मणैरास्तिकोत्तमैः धनलाभो भवेदासु नाशमेति दरिद्रता। भूभवां शम्भवां भूत्यै भक्तिकल्पलतां शुभां प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणीं। धर्मदे धनदे देवी दानशीले दयाकरे त्वं प्रसीद महेशानि यदर्थं प्रार्थयाम्यहं। धरामरप्रिये पुण्ये धन्ये धनदपूजिते सुधनं धार्मिकं देहि यजमानाय सत्वरं। रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये शिखि सखमनोमूर्ते प्रसीद प्रणते मयि। आरक्तचरणाम्भोजे सिद्धि सर्वार्थदायिके दिव्यांबरधरे दिव्ये दिव्यमाल्योपशोभिते समस्तगुणसंपन्ने सर्वलक्षणलक्षिते शरच्चन्द्रमुखे नीले नीलनीरजलोचने। चंचरीक चमू चारु श्रीहार कुटिलालके मत्ते भगवती मातः कलकंठरवामृते हासावलोकनैर्दिव्यैर भक्तिचिंतापहारिके रूपलावण्य तारुण्य कारुण्य गुणभाजने क्वणत कंकण मंजीरे लसल्लीला करांबुजे रुद्र प्रकाशिते तत्त्वे धर्माधारे धरालले प्रयच्छ यजमानाय धनं धर्मैक साधनं मातस्त्वं मे विलम्बेन दिशस्व जगदम्बिके कृपया करुणागारे प्रार्थितं कुरु मे शुभे वसुधे वसुधारूपे वसुवासववन्दिते धनदे यजमानाय वरदे वरदा भव ब्रह्मण्यैर्ब्राह्मणैः पूज्ये पार्वती शिवशङ्करे स्तोत्रं दरिद्रता व्याधि शमनं सुधनप्रदां श्रीकरे शङ्करे श्रीदे प्रसीद मयि किङ्करे पार्वतीश प्रसादेन सुरेश किङ्करे ऋतां श्रद्धया ये पठिष्यन्ति पाठयिष्यन्ति भक्तितः सहस्रमयुतं लक्ष्यं धनलाभो भवेत् ध्रुवं धनदाय नमस्तुभ्यां निधिपद्माधिपाय च भवन्तु त्वत्प्रसादान्मे धनधान्यादिसम्पदः।